धन्यवाद। ओके, थैंक यू। ठीक है उत्तर सही है आपका सर। हरि ओम स्वस्ति न इंद्रो श्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु एकादशो मरुतः वृश्चिमातरः शुभञ्जाभानु विदधेषु जन्मयः अग्निजिह्वा मनवः सूरचक्षुषु विश्वेनो देवा अवसादमन्यः भद्रं कर्णेभिः शृणुयाम भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्यस्य मयि देवहितं यदायुः शतमेन्नु शरदो अन्ते देवा जत्रा न शक्रा जरसन्तनूनां मा पुत्रासु यत्र पितरो भवन्ति मानो मध्यारे रेखतायुर्गन्तो अदितिर्जोरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समेहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपते नमः श्रीलक्ष्मीनारायणाभ्यां नमः श्रीमहेश्वराभ्यां